अतीत्य बाल्यं जगतां पते त्वम् उपेत्य पौगण्ड वयो मनोज्ञम् उपेक्षवस्सावनमुत्सवेन प्रावर्तथा गोगणपालनायाम् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृते अवतीर्णः तदेव देवारभथास्तदा यत् कदापि रामेण समं वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन श्रीरामनाम्नः स्वसखस्य वाचा मोदादगाः धेनुककाननं त्वम् उत्तालताली निवहे त्वदुक्त्या बलेन धूतेऽथ बलेन दोर्भ्यां मृदुःखरश्चाभ्यपतत्पुरस्तात् फलोत्करो धेनुकदानवोऽपि समुद्यतो धेनुकपालनेऽहं कथं वधं धैनुकमद्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौघयोद्धारमजीगतस्त्वं तदीयभृत्यानपि जम्बुकत्वेन उपागतानग्रजसंयुतस्त्वं जम्बूफलानिव तदा निरास्तः तालेषु खेलन् भगवन्निरास्तः विनिघ्नति त्वय्यथ जम्बुखौघं सनामकत्वात् वरुणस्तदानीं भयाकुलो जम्बुकनामधेयं श्रुतिप्रसिद्धं व्यदितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमद्येति सुरैनुतस्त्वं सत्यं फलं जातमिहेतिहासी बालैः समं तालफलान्यभुङ्क्ष्याः मधुद्रवसृन्ति बृहन्ति तानि फलानि मेधो भरभृन्ति भुक्त्वा तृप्तैश्च दृप्तैर्भवनं फलौघं वहद्भिरागाः खलु बालकैस्त्वं हतो हतो धेनुक इत्युपेत्य फलान्यदद्भिः मधुराणि लोकैः जयेति जीवेति नुतो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात् नारायण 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 श्रीकृष्णार्पणमस्तु।